व्याख्या मुद्रां करसरसिजैः पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीके निषण्णः अमलानः श्रीरमृतविशदैरंशुभिः प्लावयन् माम् आविर्भूयाद्दनघमहिमा मानसे वागधीशः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। संस्कृतशौर्यम् इति आमुखपटले सम्बद्धाः समेऽपि विद्वांसः समेऽपि जिज्ञासवः छात्राः सहृदयाः सज्जनाः एतस्य संस्कृतशौर्यमिति आमुखपटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्तते एतस्मिन् महाभाष्यव्याख्याने। मान्याः यथा जानन्ति भवन्तः यत् साम्प्रतं महाभाष्यस्य चतुर्थाध्यायस्य प्रथमपादस्य तत्रापि प्रथमसूत्रस्य ज्ञाप्रातिपदिकाति सूत्रस्य व्याख्यानं प्रचलति। अद्य यत् पूर्वतः एव चलति लिंग विशिष्ट परिभाषा विषये प्रातिपदिक ग्रहणे लिंग विशिष्टस्याग्रहणीते परिभाषा विषये एतस्य कानि प्रयोजनानि इति विषये एव चर्चा चलति। तत्र पूर्वदिने समास संघात ग्रहणेषु च इति प्रयोजनं दत्तम् आसीत् यत् समास संघात ग्रहणेषु चाति प्रसंगः भवति इमां परिभाषां चेत् स्वीकुर्मः। कस्य दोषः स्यात् बहोर्नयवदुत्तर पदभूम्नि यथा इह भवति बहुगोमान् बहुयवमान् एवं बहुगोमती बहुयवमति इत्यत्रापि स्यात्। किमेतस्य तात्पर्यम् इति तावत् वदामः। अत बहोर्नयवदुत्तर पदभूम्नि इति यत् सूत्रं वर्तते तत्र पूर्वं ज्ञातव्यं भवति यत् एतस्य सूत्रस्य किं तात्पर्यं वर्तते। एतत् सूत्रं कथयत् यत् उत्तरपदार्थ बहुत्ववाचिनः बहोः परस्य पदस्य नयः परस्य इव स्वरः स्यात् इति एतत् सूत्रस्य तात्पर्यं वर्तते। अर्थात् उत्तरपदार्थ बहुवाचिनः यत्र उत्तरपदार्थः बहुवाचिनः भवति स च उत्तरपदार्थः बहोः परः भवति तदा बहोः परस्य नयः परस्य इव स्वरः भवति। नयः परस्य उत्तरपदस्य यथा स्वरः तथैव बहुः इति पदात् परस्यापि उत्तरपदार्थस्य तथैव स्वरः भवति। अत्र नयस्वरः कीदृशः हि तावत् ज्ञातव्यं भवति। तेन तद्वत् अत्र उत्तरपदार्थस्य स्वरः स्यात् तस्मिन् विषये अपि अस्माभिः विचारणीयं भवति। तत्र सूत्रं वर्तते नयसुभ्याम् इति। नयसुभ्याम् इति सूत्रं कथयति बहुव्रीहौ उत्तरपदम् अन्तोदात्तं स्यात्। प्रयोगः भवति तत्र अव्रीहि सुमाशा इति। नय इत्यस्य अव्रीहि इति। एवमेव तत्र सुभाषा। अत्रापि अत्र अविद्यमानः व्रीहिः यत्र सदेशः अव्रीहिः एवं शोभनाः माशाः यस्मिन् क्षेत्रे यस्मिन् देशे सदेशः सुमाशा इति। अत्र नय इत्यस्मात् परः व्रीहि इति उत्तरपदं वर्तते। एवमेव शोभनाः माशाः इत्यत्र माशाः इति उत्तरपदं सु इत्यस्मात् वर्तते। तर्हि अत्र उत्तरपदं
तत्र अन्तोदात्तं भवति। एवमेव बहोर्नयवदुत्तरपदभूम्नि इत्यत्र उत्तरपदार्थ बहुत्ववाचिनः बहोः परस्य अत्र पदस्य नयः परस्य इव स्वरः स्यात् अर्थात् अन्तोदात्तं स्यात्। अत्र कथं भवति तस्य स्वरूपं यथा अत्र प्रयोगः दत्ता वर्तते बहुगोमान् बहुयवमान् इति। बहवः गोमन्तः अस्य इति विग्रहे समासे बहुव्रीहि समासे कृते सति बहुगोमान् इति रूपं सिद्ध्यति। अत्र बहुशब्दः बहुत्ववाची वर्तते बहवः इत्येव रूपेण। तस्मात् परः अत्र उत्तरपदं गोमन् इति वर्तते। तेन यद्यपि नयसुभ्याम् इत्यस्य अत्र प्राप्तिर्नास्ति किन्तु नयसुभ्याम् इतिवत् अत्रापि समासान्तोदात्तं भवति। तेन बहुगोमान् इत्यत्र बहुयवमान् इत्यत्र गोमान् इत्यत्र मा घटकः अकारः, बहुयवमान् इत्यत्र वकार घटकः अकारः तत्र अनुदात्तौ भवतः। अत्र एवमेव बह्व्यः गोमत्यः बहवः यवमत्यः अस्य एवं रूपेण यदा विग्रहः क्रियते तर्हि अत्र किं भवति? अत्र उत्तरपदं यद् वर्तते तस्य अत्रापि किम् अनुदात्त अन्तोदात्तता स्यात्। एवं बहुगोमति बहु इत्यत्रापि स्यात्। यतो यत् प्रातिपदिकलिङ्ग विशिष्टस्य ग्रहणम् इति रीत्या यथा गोमत् यवमत् इत्यस्य ग्रहणं भवति तथैव अत्र गोमति बहुमति यवमति इत्यस्यापि ग्रहणम् अत्र भवितुम् अर्हेत् इति अयं दोषः। अतएव कैयटः कथयति बहुशब्दात् उत्तरपदबहुत्वे वर्तमानात् यत् परं पदं तदन्तस्य समासस्य न इव स्वरः भवति इति एतत् सूत्रस्य अर्थः। तेन अत्रापि अन्तोदात्तता स्यात्। तेन बहवः गोवन्तः से बहुगोवान् इत्यत्र सुभ्याम् इति समासान्तोदात्तत्वं भवति। बहुगोमति इत्यस्य विषये बहवः गोमन्तः अस्याः इति बहुव्रीहि समासः उक्तस्य अत्र गीपि कृते सति समासः संघातरूपः कारी इति लिंग विशिष्ट समासः ग्रहणात् समासान्तत्वाभावात् ईकारः पित्वात् अनुदात्तः भवति। ईकारस्तु पूर्वम् उदात्तो भवति एवं रूपेण अत्र चिन्तितम्। फलतः अत्र दोषः। अत्र एतस्मिन् विषये भाष्यकारः किञ्चित् समादधाति। किञ्च तत्समाधानं पश्यामस्तावत्। संघात पदाक्षेप भाष्यम् इति विषये किमुच्यते समास संघात ग्रहणेषु इति उच्यते यदवयव ग्रहणं प्रयोजनम् एव एतस्याः परिभाषायाः कुसूल कूप कुंभशालं बिले कुसूली बिलम इति यथा स्यात्। अर्थात यद अवयव ग्रहणं प्रयोजनम् यद अवयव ग्रहणं प्रयोजनम् एव एतस्याः परिभाषायाः। अत्र बहुशब्दात् अत्र यत् सूत्रं वर्तते अत्र यस्य सूत्रस्य अस्मिन् स्थले चर्चा कृता आसीत् यत् नय बहुत्तरपद भूमि इत्यत्र उत्तरपदार्थ बहु उत्तरपदार्थ वद तत्र उत्तरपदार्थवत् बहुत्ववाचिनः बहोः पदस्य परस्य अत्र विषये उच्यते यत् अवयव ग्रहणं प्रयोजनम् एव एतस्याः परिभाषा। यत् अवयव ग्रहणम् अत्र कृतं वर्तते तो अवयव ग्रहणम् एव एतस्याः परिभाषायाः। अत्र कुशूल कूप कुंभशालं बिले कुशूली बिलम इति यथा अत्र प्रयोजनं वर्तते। कार्यं किमस्ति? यत्र कार्यं भवति तस्यैव ग्रहणं क्रियते। उत्तरपदं पूर्वपदम् इति समासावयववाचकम् एतौ शब्दौ वर्तेते। यथा अत्र उत्तरपदस्य इति ग्रहणं वर्तते बहुर्नय नयवद् उत्तरपदभूमि इत्यर्थः उत्तरपदस्य। एवमेव तत्र कुसूल कूप कुंभशाल बिले अत्रापि
पूर्वपदस्य कार्यत्वं वर्तते न तु संघातस्य इति पूर्वपदान्तत्वं तत्त्वं भवत्येव। अतः समासग्रहणस्य अत्र अवयवग्रहणं प्रयोजनम् एव एतस्याः परिभाषायाः तत्र संघातग्रहणं प्रयोजनं नास्ति इति अनेन आयातम्। तेन कुशुली बिलम् इत्यत्र कुशूल बिलम् इत्यपि सिद्ध्यति, कुशुली बलम् इत्यस्ति यत्र पूर्वपदस्य यत्र कार्यत्वं वर्तते न तु संघातस्य इति पूर्वपदन्तम् अन्तोदात्तं भवति इति समाहितं भागवता भाष्यकारेण तथैव नागेशभट्टेन। अग्रे तत्रुच्यते विभक्तौ चोक्तम् किमुक्तम् नवा विभक्तो लिंग विशिष्टा ग्रहणात् विभक्ति विषये तत्र लिंग विशिष्ट ग्रहणं न भवति। एतस्य तात्पर्यं वदति कैयटः। उगिदचाम इत्यत्र उक्तं यथा गोमान् इत्यत्र नुम् भवति एवं गोमति इत्यत्रापि प्राप्नोति तत्र परिहारः उक्तः नवा विभक्तौ लिंग विशिष्टा ग्रहणात्, अर्थात विभक्ति विषये लिंग विशिष्ट ग्रहणं न भवति। यतो हि अत्र उगितां सर्वनामस्थाने साधातोः इति सूत्रेण सर्वनामस्थाने परे तत्र उगितः तत्र नुमागमः भवति। एवमेव तत्कार्यं यथा तत्र भवति तथैव अत्र गोमति इत्यत्र न भवति। गौ अस्ति अस्याः इति गोमति इति सिद्ध्यति अयन्या रीत्या उगितस्य लिङ्गेऽपि कृते सति अत्र गोमति इत्यत्र नुमागमः न भवति। सुविभक्तौ सत्याम् अविभक्तौ सत्याम्, अन्यथा गोमन्ति गोमन्त्यो गोमन्त्याः इति स्यात्, तथा न भवति। कथं तत्र नवा लिंग विशिष्टा ग्रहणात् विभक्ति विषये लिंग विशिष्ट ग्रहणं न भवति एवं तत्र प्रतिपादितमस्ति। अर्थात विभक्त्याश्रय कार्य क्रियमाणे लिंग विशिष्ट परिभाषा न प्रवर्तते, अतः अत्र दोषः न भवति इति अनेन समाहितम्। अग्रे उच्यते एते अस्याः परिभाषायाः दोषाः एतानि च प्रयोजनानि स्युः। अर्थात तत्र दोषाः अपि गणिताः प्रयोजनानि अपि गणितानि सन्ति। तर्हि किमत्र करणीयम्? कश्चन विचारः भवति भाष्यदृष्ट्या। एते दोषाः समभूयांसो वा, अर्थात यावन्तः दोषाः तावन्ति प्रयोजनानि उभयोः तत्र स्थितिः समाना वर्तते इति वा, अथवा दोषाः अधिकाः वर्तन्ते प्रयोजनानि अल्पानि सन्ति इति वा, किं करणीयम् अत्र? अत्र भाष्यकारः अतीव शोभनतया उत्तरं ददाति। कथयति तस्मान्नार्थो अनया परिभाषया एते दोषाः समभूयांसो वा तस्मान्नार्थो परिभाषाया अनया परिभाषायाः प्रयोजनम् इति वक्ति तदकर न हि दोषाः सन्ति इति परिभाषा न कर्तव्या, लक्षणं वा न परिणेय। अर्थात एवमस्ति दोषाः सर्वत्र वर्तन्ते। एवमेव काचित् कन्या भवति सर्वगुण संपन्ना सा न भवति, केचन दोषाः तस्यां भवन्ति, किं तर्हि तस्य परिणयः न स्यात्, सा तत्र आजन्म कुमारी एव भवेत्। एवमेव परिभाषा अपि वर्तते। अत्र दोषाः अपि सन्ति प्रयोजनानि अपि सन्ति, तो अत्र दोषाः सन्ति इति परिभाषा न कर्तव्या इति एवं न। लक्षणं वा न परिणयम् इत्यपि नास्ति। अतएव अत्र अपरः तत्र दृष्टान्तः दत्तः वर्तते। न हि भिक्षुकाः सन्ति इति स्थाल्यो नाधिश्रियन्ते न च मृगाः सन्ति इति यवनोप्यन्ते। अत्र बहवः भिक्षुकाः सन्ति, चेत् स्थाल्यारोपणं स्यात् तर्हि यद् भक्ष्यं सज्जं स्यात् तेन सर्वे एते भिक्षुकाः ग्रहीष्यन्ति इति कृत्वा स्थाल्ये न आरोप्य तत्र अधिश्रियते एवं न करणीयम्। यतो हि येषां यः भागः तेपि ग्रहीष्यन्ति, येषां भागः नास्ति न ग्रहीष्यन्ति। एवं यत्र दोषाः वर्तते तत्र एषा परिभाषा तत्र नाङ्गीक्रियते,
यत्र तत्र प्रयोजनानि सन्ति तत्रैव अङ्गीक्रियते एवं रूपेण वक्तुं शक्यते। न च मृगाः सन्ति इति यवानोप्यन्ते एवमेव। बहवः मृगाः चरन्ति इति कृत्वा अत्र यवानां वपनं न करणीयम् इत्यपि नास्ति, अन्यथा भवतः भोजनमेव कथं स्यात्। फलतः तेषां वारणं यथाशक्ति करणीयम् भवेत्। अनन्तरं तत्र अतः यवानामपि वपनं करणीयमेव। दोषाः खल्वपि साकल्येन परिगणिताः। अस्यां परिभाषायां ये दोषाः वर्तन्ते तेषामपि साकल्येन गणना सञ्जाता। प्रयोजनानाम् उदाहरणमात्रं, प्रयोजनानां केवलं उदाहरणमात्रम् अत्र दत्तं। कुत एतत्? न हि दोषाणां लक्षणम् अस्ति, यतोहि दोषाणां यानि लक्षणानि तानि दोषाणां तत्र लक्षणं तथा नास्ति। तस्मात् यानि एतस्याः परिभाषाः प्रयोजनानि, यानि दोष तत्र दोषाणां लक्षणम् अस्ति, दोषाणां लक्षणं स्वरूपं तथा नास्ति, येन एषा परिभाषा न करणीया भवेत् इति कृत्वा अत्र सा परिभाषा क्रियते। कथं क्रियते? यानि एतस्याः परिभाषाः प्रयोजनानि, एतस्याः परिभाषायाः यानि प्रयोजनानि पूर्वं कथितानि सन्ति तानि प्रयोजनानि साधयितुम् एषा परिभाषा करणीया एव। अतः भाष्यकारः कथयति प्रयोजनानां तत्र प्रयोजनानि तदर्थम् एषा परिभाषा कर्तव्या। प्रतिविधेयं च दोषेषु, दोषाणां परिहारः करणीयः, तेषां प्रतिविधानं करणीयं। प्रतिविधानं अर्थात् अत्र परिभाषा अनित्यत्व ज्ञापनार्थं तथा करणीयं येन तत्र अनित्यत्वात् सर्वत्र प्रवृत्तिः न भवति, इष्टस्थले तस्याः परिभाषायाः प्रवृत्तिर्भवति। प्रतिविधेयं च दोषेषु इति विषये कैयटः लिखति। अच प्रकरणे शक्ति लांगलांकुश इत्यत्र वार्तिके घटकर्णेनैव घटी ग्रहण सिद्धे यद घटी ग्रहणं कृतं तत् अस्याः परिभाषा अनित्यत्व ज्ञापनार्थं। तेन इयं परिभाषा अनित्या भवति। इष्टस्थले प्रवर्तते यत्र तस्याः परिभाषायाः स्वीकारे दोषः तत्र एषा परिभाषा न करणीया भवति अनित्यत्वात्। तेन अनिष्ट विषये नोत्तिष्ठते। अनिष्ट विषये अर्थात यत्र एषा एतस्याः परिभाषाः स्वीकारे दोषः भवति तत्र एषा परिभाषा न करणीया भवति। एवं रूपेण तत् समाहितं भगवता भाष्यकारेण। अग्रे तावत् ज्ञाप ग्रहणस्य प्रयोजनम् अत्र दर्श्यते। तद्धित विधानार्थं तु ज्ञाप ग्रहणं कर्तव्यं ज्ञावन्तात् तद्धितोत्पत्तिर्यथा स्यात्। अत्र यथा पूर्वयुक्तम् आसीत् ज्ञाप प्रातिपदिकात् इति सूत्रस्य तावत् अधिकारः आपञ्चम परिसमाप्ते वर्तते। पंचमाध्याय समाप्ति पर्यन्ते अधिकारस्य सत्त्वात् अत्र अस्मिन्नेव प्रक्रमे अत्र स्त्री प्रत्ययाः अपि उक्ताः सन्ति। तर्हि स्त्री प्रत्ययान्ताः तावत् प्रातिपदिकात् भवन्ति, किन्तु ये तद्धित प्रत्ययाः तत्रापि ज्ञा प्रातिपदिकस्य अधिकारः भवति। तेन ज्ञन्तात् आवन्तात् प्रातिपदिकाच्च एते तद्धित प्रत्ययाः भवन्ति इति तत्र प्रमाणितं भवति। अतएव तद्धित विधानार्थं च ज्ञाप ग्रहणं कर्तव्यम् इति भाष्यकारः वदति। ज्ञन्तात् आवन्तात् तदितोत्पत्तिर् यथा स्यात्। यथा कालितरा, हरणितरा, खट्वातरा, मालातरा। अत्र काली शब्दात् हरिणी शब्दात् तर प्रत्ययः भवति। एवं खट्वा शब्दात् माला शब्दात् अत्र तर प्रत्ययः भवति। तेन ह्रस्वे कृते सति अत्र प्रयोगः एव अत्र कालितरः, हरणितरः, खट्वातरः, मालातरः एते प्रयोगाः भवन्ति। अत्र प्रश्नः भवति यत् ज्ञाप ग्रहणम् अत्र न भवेत्, तर्हि अत्र
तर प्रत्ययः कथं स्यात् यतोहि अत्र एतस्य प्रातिपदिक संज्ञा नास्ति तदा अत्र ज्ञान ग्रहणस्य एतत् प्रयोगः अत्र भवितुमर्हति। प्रश्नः भवति किं पुनः कारणं सिद्ध्यति विप्रतिषेधाद्धि तद्धित बलीयस्त्वम् विप्रतिषेधाद्धि तद्धितोत्पत्तिर्प्राप्नोति। तात्पर्यं किं वर्तते यदा ज्ञावन्तात् ग्रहणं न क्रियते तर्हि अत्र किं स्यात् इत्थमेव वक्तुं शक्यते पूर्वं तत्र ङीप् भवतु आप् भवतु अनन्तरं तद्धित् प्रत्ययः भवन्तु अतः तद्धितान्तदपि ज्ञावन्ता तत्रापि प्रत्ययः स्यात् तदा उच्यते एवं न अत्र विप्रतिषेधः स्यात् यतोहि स्त्री प्रत्ययस्य अवकाशः यत्र प्रकर्षः न विवक्षते काली इत्यत्र तत्र भवितुम् अर्हति। यथा प्रकृष्ट एवं एव तत्र प्रकृष्टा काली इति प्रकृष्टतरा प्रकृष्टा हरिणी इति हरिणीतरा प्रकृष्टा खट्वा इति खट्वातरा प्रकृष्टा माला इति प्रकृष्टा अत्र अतिशयने तरवीयसुनौ इत्यनेन तरप्रत्ययः भवति चेत् अत्र तत्र काली इत्यत्र चरितार्थः प्रकर्ष प्रत्ययस्य अवकाशः यत्र स्त्रीत्व विवक्षा यथा कालीतरा इत्यत्र वर्तते तत्र भवितुमर्हति। स्त्रीत्व प्रकर्षयोस्तु युगपद विवक्षायां परत्वात् प्रकर्ष प्रत्ययः स्यात् अर्थात् तर प्रत्ययः एव स्यात् कालतरः इत्येव रूपं स्यात् कालीतरः इति रूपं न स्यात्। अतः अत्र ज्ञापग्रहणं क्रियते। यदा ज्ञापग्रहणं क्रियते तदा कालशब्दात् पूर्वं ङीप् भवति अनन्तरं तत्र सः तत्सः प्रत्ययः वर्तते। एवं रूपेण अत्र विचारितं वर्तते स्त्रीत्व प्रकर्षेति युगपद विवक्षायां परत्वात् प्रकर्ष प्रत्ययः स्यात्। पुनः अत्र कैयटः संकते ननु स्त्रीत्वस्य अन्तरङ्गत्वात् तन्निमित्तः प्रत्ययः अन्तरङ्गः प्रकर्षसु बाह्य प्रतियोग्यपेक्षत्वात् बहिरङ्गात् तस्मात् तन्निमित्तस्य प्रत्ययस्य बहिरङ्गत्वम् अन्तरङ्ग बहिरङ्गयोश्च अयुक्तः प्रतिषेधः तथा च भक्षते स्वार्थम अभिधाय शब्दः निरपेक्षो द्रव्यमाह समवेतम समवेतस्य वचने लिंगम संख्यां विभक्तिं चाभिधाय तान् विशेषणान् अपेक्षमाणञ्च कृष्णम् आत्मानं प्रिकुस्नादिषु ततः प्रवर्तते असौ इति विभक्त्यन्त इति। एवं अत्र विचारितवान् किं तात्पर्यम् एतस्य कैयटकथनस्य विचारयामस्तावत् वयम्। अत्र स्त्रीत्वस्य अन्तरङ्गत्वात् तन्निमित्तः प्रत्ययः अन्तरङ्गः। कारणं किं भवति यत् ये शब्दाः सन्ति तेषां शब्दानाम् अर्थाः वर्तन्ते। यथा राम शब्दः वर्तते राम इति शब्दः पूर्वं स्वम् अर्थम् अर्थात् स्वार्थं जातिं वदति रामत्व जातिः राम व्यक्तिः अनन्तरं लिंगम् अनन्तरं संख्या अनन्तरं कारकम् इति अयं क्रमः वर्तते। सर्वथा अन्तरङ्गः तस्य अर्थः जातिरूपः अर्थः अनन्तरं व्यक्तिरूपः अर्थः अनन्तरं लिंगरूपः अर्थः अनन्तरं संख्यारूपः अर्थः अनन्तरं कारकरूपः अर्थः। एते समेपि अर्थाः पञ्च प्रातिपदिकानां पञ्च अर्थाः भवन्ति पञ्च अर्थाः एते सूचिताः वर्तन्ते। तो अत्र यः प्रकर्षः एतेभ्यः अर्थेभ्यः बहिर्भूतः एते सर्वेपि तस्य प्रातिपदिकार्थत्वेन कथ्यन्ते। द्रव्यलिंग संख्या द्रव्य जाति द्रव्यलिंग संख्या कारकाणि एतानि सन्ति तत्र। तो अत्र किं भवति प्रत्ययः यः भवति तरप्रत्ययः स प्रकर्षबोधकः वर्तते। स्त्री प्रत्ययः यः वर्तते सः
तत्र स्वार्थत्वेन उपस्थितः भवति, प्रातिपदिकार्थत्वेन उपस्थितः भवति, अतः सः अन्तरङ्गः वर्तते। अतएव अत्र कैयटः प्रतिपादयति ननु स्त्रीत्वस्य अन्तरङ्गत्वात् तन्निमित्तः प्रत्ययः अन्तरङ्गः प्रकर्षस्तु बाह्यप्रति योग्यपेक्षत्वात् बहिरङ्गः वर्तते। अत्र उच्यते ननु स्त्रीत्वस्यापि अंतरंगत्वात् तन्निमित्तः प्रत्ययः अंतरंगः प्रकर्षः, तो तन्निमित्तस्य प्रत्ययस्य बहिरंगत्वम्। अतः प्रकर्ष यथा प्रकर्ष अर्थः बहिरंगः तथैव तन्निमित्तकः यः तरप् प्रत्ययः सोऽपि बहिरंगः भवति। अतः उच्यते अंतरंग अत्र तन्निमित्तस्य प्रत्ययस्यापि बहिरंगत्वम्। तो अंतरंग बहिरंगयोः अयुक्तः प्रतिषेधः, अंतरंग बहिरंगयोः तत्र प्रतिषेधः न भवितुमर्हति। अतएव कथम तत्र भाष्यकारः वदति स्वार्थम अभिधाय शब्दः निरपेक्षा द्रव्यम आ। तो स्वार्थम अभिधाय तत्र स्वार्थम अर्थात तत्र स्वार्थम जाति द्रव्य लिंग संख्या कारकम इत्यादि स्वार्थम प्रातिपदिकार्थम स्वार्थम इत्यस्य अर्थः भवति। तो स्वार्थम अभिधाय कथयित्वा शब्दः निरपेक्षः, निरपेक्षा सन तत्र निरपेक्षार्थः स्वार्थापेक्षरहितः, निरपेक्षा नाम स्वार्थापेक्षरहितः द्रव्यम आह, द्रव्यम कथयति। अतः प्रत्ययोपि बहिरंगः भवति। फलतः तो स्वार्थ तत्र संवेतम संवेतस्य च वचने संवेतम संवेतस्य च वचने लिंगम संख्या विभक्तिं च विधाय तान् विशेषणान् अपेक्षमाणान् च कृष्णम आत्मानं कृष्णादिषु अर्थेषु ततः प्रवर्तते असौ विभक्त्यन्तः इत्युक्तं वर्तते। एवं तर्हि एतत् क्रम अनाश्रयणे लौकिके प्रयोगे पदादुच्चारिताद् युग पदार्थः प्रतीयन्ते। अर्थात एवं तर्हि एतत् क्रमानाश्रयण यथा एतत् क्रम से आश्रयण न क्रियते लौकिके प्रयोगे, तो पदात् उच्चरितात् युग पदार्थः, उच्चरितात् पदात् युग पदार्थः प्रतीयन्ते। अर्थात तेषां युग पदार्थः युगत्वेन तेषां प्रतीति भवति इति लौकिकार्थ व्यवस्थांगीकारेण प्रातिपदिकार्थगत स्त्रीत्व प्रकर्ष विवक्षाश्रयेण प्रतिषेधः अत्र कथितः वर्तते। एवं रूपेण अत्र समाधानं कैयटेन कृतं वर्तते। तो इत्थम् अत्र प्रतिषेधः हेतोत्पत्तिः प्राप्नोति इति शब्दस्य अत्र विचारः सञ्जातः। अग्रे तावत् भाष्यकारः वार्तिककारः वार्तिकं वदति तत्र समासान्तेषु दोषः। अत्र ज्ञाप ग्रहणे भवान् यद्यपि उक्तवान् यत् ज्ञाप ग्रहणम् अत्र करणीयं भवति तत् असिद्धं न भवति। तो हि अनया परिभाषा वां परिभाषां ज्ञापयति प्रातिपदिकग्रहणे लिङ्गविशिष्टस्यापग्रहणं तेनैव सर्वं सिद्ध्यति। किन्तु अत्र ज्ञापग्रहणे विषये तद्धित विषये दोषः अत्र दत्तः वर्तते, तस्य विषये चिन्तनं जातम्। अधुना तत्र ज्ञापग्रहणे तत्र दोषम् उच्यते, तत्र समासान्तेषु दोषः, समासान्त विधान विषये दोषः भवति। कथं तेन समासान्तेषु दोषः भवति बहु गोमत का बहु यवमत का। बहवः गोमन्तः यस्यां नगर्यां सा नगरी बहु गोमत का बहूनि यवानि सन्ति यस्यां नगर्यां तन्नगरं भवति बहु यवमात्का। अत्र स्वार्थिकं प्रत्ययः एवं रूपेण अत्र विचारः भवति। अत्र बहुव्रीहि समासः बहवः गोमन्तः बहवः यवमन्तः यस्यां नगर्याम् इति विषये अत्र बहुव्रीहि समासः भवति। बहुव्रीहि कृते सति अत्र ङीपि सति कवुत्पत्तौ गोमतीक इति प्राप्नोति पूर्वं समासान्त प्रत्यय सति। अतएव अत्र एवं उच्यते। अतः फलपूर्वम् अत्र समासान्तोदात्तता न भवति। यतो हि अत्र बहवः गोमन्तः अस्याम् इति बहुव्रीहि कृते
गीपि च कबुत्पुत्तौ गोमतीका इति रूपं स्यात् गो तत्र गोमत्का इति रूपं न स्यात् एवम् उच्यते। तत्र उच्यते समासान्तापि ज्ञावन्ताः स्युः, समासान्ताः अपि तत्र ज्ञावन्तासु तेन गोमतीका बहु गोमतीका बहु यमतीका इति रूपं तत्र स्यात्। त्युङोश्च ग्रहणम्, ति इत्यस्य उङोः इत्यस्यापि ग्रहणं करणीयम् अत्र ज्ञातविषये। उङ् ग्रहणेन उच्यते त्युङः अर्थात् ति इत्यस्य उङ् इत्यस्य अनयोः अपि उदाहरणं तत्र वर्तते, तदर्थम् अत्र वयं गच्छामः इत्युक्तवान्। तदा उच्यते तत्र युवतिका ब्रह्मबन्धुका इति रूपम् अत्र युवतिका ब्रह्मबन्धु इत्यर्थः। अत्र अज्ञाताद्यर्थ विवक्षायां मूढान्तात् कप् प्रत्ययः इष्यते। अत्र विचारः भवति यत्युङो ग्रहण, यतोहि 9 स्त्री प्रत्ययाः वर्तन्ते। के ते सन्ति? तत्र टाप् डाप् चाप् गीप् गीस् गीन् इति 6 प्रत्ययाः। अनन्तरं श्फ ति एवं तत्र उङ् प्रत्ययः, श्फाति उङ् प्रत्ययः। अत्र आवन्त ग्रहणेन तत्र प्रयोजनं दत्तावन्त ग्रहणस्य। एवं अत्र ग्यन्त इत्यस्यापि उदाहरणम् अत्र दत्तं, तत् प्रयोजनम् अपि दर्शितं वर्तते। ज्ञानग्रहणं ज्ञावन्तात् तद्धितोत्तरं यथा स्यात् इत्यस्य। किन्तु उङ् इत्युङ् इत्यस्य ग्रहणं तथा नास्ति। कथं तत्र ग्रहणं भवितुमर्हेत् इति प्रश्नः जायते। अतएव अत्र प्रश्नः भवति त्युङोश्च ग्रहणं, त्युङोश्च ग्रहणं चिकित्सापि कर्तव्यं येन युवतिका इत्यत्रापि स्यात्, बहु ब्रह्मबन्धुका इत्यत्रापि स्यात्। तत्र ब्रह्मबन्धु इत्यत्र बहुव्रीहि समासः भवति। अत्र च किं जायते? ब्रह्मबन्धुका इति भवति, तत्रापि स्वरूपं जायते। अतः किं समाधानम् एतस्य करणीयम्? उच्यते ऊङ् ग्रहणे तावन्नार्थः नास्ति अत्र विशेषः। ऊकारान्तात् उत्पत्तौ सत्याम् ऊङन्तात् वा स्यात्। अत्र किमस्ति? ऊ इति शब्दः उकारान्तः वर्तते। यदा उङ् इति प्रत्ययः भवति तस्याम् अवस्थायाम् उकारान्तात् उत्पत्तौ अत्र दीर्घे सते अत्र बधू इति भवति। अत्र अन्तादिवच्चेतेन तत्र प्रातिपदिकत्वम् आश्रित्य कार्यं कर्तुं शक्यते। अतः उङ् विषये तावत् तत्र किमपि कापि आपत्तिर्न भवति। उकारान्ताद् उत्पत्तौ सत्याम् ऊङन्ताद् वा स्यात्, ङन्त् इति स्यात्। इदं तर्हि युवतितरा ब्रह्मबन्धुतरा इति प्रयोजनं जातं वर्तते। अत्र जातेश्च पुंवद्भाव प्रतिषेधं मन्यते, तेन यौवनस्य जातिरूपत्वात् अत्र। एवं ब्रह्मबन्धुतरा अत्र नद्याः शेषस्य अन्यतरस्याम् इति विकल्पेन अत्र ह्रस्वः इति तत्र जातम्। तत्र युवतितरा ब्रह्मबन्धुतरा इत्यत्र अनयोः सिद्धिः कथं स्यात्? यदर्थम् अत्र त्युङ् ग्रहणमपि करणीयम् इति कथयति चेत् अत्र विषये परिहारं वदति वार्तिककारः। तदन्तस्य च प्रत्ययार्थेन अयोगात् तद्धिता नुत्पत्तिः। तदन्तस्य च ज्ञावन्तस्य प्रत्ययार्थेन अयोगात् तद्धितोत्पत्तिर्न प्राप्नोति, अर्थात् प्रत्ययार्थे तस्य योग्यता नागच्छति। तदन्तस्य ज्ञावन्तस्य प्रत्ययार्थेन, तदन्तस्य
च ज्ञावन्तस्य तदन्तस्य इत्यस्य किं तात्पर्यम् अत्र वर्तते? तदन्तस्य प्रत्यार्थेन आयोगात् तदितानुत्पत्तिः इति यत् अत्र वार्तिकमस्ति एतस्य किं तात्पर्यम्? तो अत्र तदन्तस्य च अर्थात् ज्ञावन्तस्य, तदन्तस्य इत्यर्थः ज्ञन्तस्य आवन्तस्य उङन्तस्य त्यन्तस्य इति एव रूपेण करणीयम्। ज्ञावन्तस्य प्रत्ययार्थेन अयोगात्, प्रत्यार्थेन सम्बन्धाभावात्, अयोगात् नाम संबंधाभावात्, प्रत्यार्थेन संबंधाभावात् तद्धितोत्पत्तिरत्र न प्राप्नोति। यथा कालितरा हरिणीतरा खट्वातरा मालातरा इति अत्र भी उच्यते। किं कारणम्? ज्ञावन्तम् एतत् स्त्री प्रधानम्, ज्ञावन्तम् एतत् स्त्री प्रधानम्, न च स्त्रीत्वस्य प्रकर्षाप्रकर्षमस्तः। स्त्रीत्वस्य अर्थस्य प्रकर्षाप्रकर्षो न भवतः। अतः अत्र ज्ञावन्तस्य स्त्री प्रधानत्वात् अत्र प्रवृत्तिर्न भवति ज्ञवादीनाम् इति कश्चित् कथनस्य आशयः। उच्यते नैष दोषः। किं कारणं? नैष दोषः ज्ञावन्तम् एतत् स्त्री प्रधानं न च स्त्रीत्वस्य प्रकर्षाप्रकर्षः इति प्रतिपादितम्। अत्र यत् सूत्रम् अत्र वर्तते तस्मिन् विषये अत्र चर्चा करणीया भवति। किमस्ति तत्र? अत्र एवमस्ति यत् ज्ञावन्तमेति स्त्री प्रधान न च स्त्रीत्वस्य प्रकाशावक नैष दोषः न किंचित उच्यते एवं जातीयकाद उत्पत्तव्यम एवं जातीयकात् न। अर्थात एवं तत्र स्वरूपम किंचित निर्धारितम नास्ति, यह एतत् स्वरूप मत स्यात् प्रातिपदिकादिकं स्यात् तस्मात् चेत् अस्य अन्यस्मात् न भवेत्, एवं नास्ति। तर्हि तत्र ज्ञावन्तमेत स्त्री प्रधानम न च स्त्रीत्वस्य प्रकाशापकः नैष दोषः न किंचित् उच्यते एवं जातीयकात् उत्पत्तव्यम एवं जातीयकात् न। अर्थात एवं स्वरूपवत् प्रातिपदिकात् अत्र प्रत्ययः करणीयः एवं स्वरूपवत् प्रत्ययान्तात् कारण तत्र कार्यं न करणीयम् इत्थम् अत्र विचारः भवति। उच्यते नैष दोषः अर्थात् न कश्चित् दोषः इति विषये वदति। अत्र न किंचिदुच्यते एवं जातीयकात् उत्पत्तव्यम् ये जातीयकात् न इति। एवं भूतं यत् स्वरूपं भवति तस्मात् तदितोत्पत्तिर्भवति, एवं भूतं यत् स्वरूपं तस्मात् तदितोत्पत्तिर्न भवति इति कश्चित् अत्र एवं भूतः कश्चन नियमः भवति चेत् तर्हि तथा वक्तुं शक्यते। किन्तु अत्र तथा नास्ति। अत्र किं भवति? अत्र न किंचित् इच्छते एवं जातीयकात् उत्पत्तव्यम् एतं जातीयकान् इति विषये एतावत् उच्यते। अधिशायने तम् विश्रौ, अधिशायने अर्थे तम् प्रत्ययः इष्ठन् प्रत्ययः भवति। तिङश्च तिङन्तादपि तरं प्रत्ययो भवतः। एवमेव अत्रापि तथैव उच्यते यस्य च प्रकर्षः तस्य प्रकर्षे प्रत्ययः भविष्यति। यस्य च प्रकर्षः वर्तते तस्य प्रकर्षे प्रत्ययः भवति। तिङः प्रकर्षः वर्तते तर्हि तिङः प्रत्ययः भवति। समास विषये तत्र क्रियते तत्रापि तथैव भवति। एवम् उच्यते। एवं तत्र एतावत् विष्णौ तिङश्च इति यस्य च प्रकर्षः अस्ति तस्य प्रकर्षे प्रत्ययः भविष्यति। यस्य प्रकर्षे यस्य च प्रकर्षः अस्ति तस्य प्रकर्षे प्रत्ययः भविष्यति। यस्य च प्रकर्षः कथ्यते यस्य प्रकर्षः अस्ति तस्य प्रकर्षे प्रत्ययार्थात् तरत्वः प्रत्ययो भवतः। अस्ति च प्रधानस्य गुणस्य प्रकर्षः। प्रकर्षः कथं भवति? अप्रधानस्य गुणस्य प्रकर्षः भवति।
अतः तत्र क्रियते कार्यम कार्यम इत्यत्र, अतएव तत्र कार्य का प्रसवते तत्र उच्यते यत् अस्ति च अप्रधानस्य गुणस्य प्रकाशः, प्रधानस्य गुणस्य प्रकाशः एवं खल्वपि शुक्लतरः कृष्णतरः इति भवति। अत्र तथैव भवति। सर्वत्र सर्वस्य प्रधानस्य न विना भेद बुद्धेतुना प्रकाशावितेनापि शब्दस्य उपैति वाच्य। तात्पर्यं किम् अस्ति? सर्वस्य प्रधानस्य, सर्वस्यैव प्रधानस्य एवं रीत्या अत्र एतस्य समाधानम्, एतस्य पूर्वं विचारः यः वर्तते तमुक्त्वा अत्र अन्य विचारं वदिष्यति आचार्यः। अत्र किमस्ति? अत्र उच्यते द्रव्यं प्रधानं गुणस्य प्रकर्षे प्रत्ययः उत्पद्यते। द्रव्यं प्रधानं भवति, गुणस्य तत्र गुणस्य च प्रकर्षे प्रत्ययः उत्पद्यते। यथा शुक्लतरा, शुक्ला इत्यर्थे अतिशय शुक्लवती एवं रूपेण तत्र स्वरूपं जायते। अग्रे किम् अस्ति? अग्रे तत्र विचारः भवति सर्वस्यैव प्रधानस्य भेद हेतुना विना न प्रकर्षः विद्यते। यः कश्चन अपि प्रधानः भवति तस्य भेद हेतुना विना, यावत् तत्र भेदः न भवति तावत् तत्र शास्त्र प्रक्रमे अत्र न भवति। कथं? ततश्च कलितरेखावपि कर्ण खल्व काल गुण प्रकर्षात्मना एवं रूपेण तत्र गन्तव्यमासीत्। एवं अत्र उच्यते। अर्थात अत्र प्रधानस्य ग्रहणं करणीयं। सर्वस्य प्रधानस्य न विना भेद हेतुना विना न सर्वस्य प्रधानस्य प्रकर्षः विद्यते, नापि शब्दस्य वाच्यताम् उपैति। शब्दस्य तत्र वाच्यता अपि तत्र कल्पितर्थरे भवति। एवम् अत्र विचारितम्। अग्रे उच्यते उक्तं वा, अर्थात् इति समस्ये पूर्वे प्रतिपादितमस्ति। किम् उक्तमस्ति, किं प्रतिपादितमस्ति? सिद्धं तु स्त्रियाः प्रातिपदिक विशेषणत्वात् स्वार्थे टवादयः इति। अर्थात् स्त्री प्रत्ययः इति प्रातिपदिकस्य विशेषणं भवति। सिद्धं तु स्त्रियाः प्रातिपदिक विशेषणत्वात् स्वार्थे टावादयः। अर्थात् तत्र इत्यर्थोऽपि तत्र प्रातिपदिकस्य वाच्यः भवति, अथवा प्रातिपदिक विशेषणत्वात् अत्र स्वार्थे टाप् प्रत्ययः अत्र वर्तते। अयं टाप् प्रत्ययः तत्र भिन्नः। तत्र प्रातिपदिक विशेषणं स्त्रीग्रहणम्, अत्र स्त्रीग्रहणं प्रातिपदिके स्त्रीलिंगे वर्तमानं यत् प्रातिपदिकं, तस्मात् टाप् स्यात्। स्वार्थिकौ अष्टौ आवादयः, अत्र अष्टौ इत्युक्तम्। अस्माभिः नव प्रत्ययाः कथिताः वर्तन्ते, अश्फ इत्येव वर्तते, किन्तु अश्फ प्रत्ययान्त स्वतंत्र प्रयोगः नास्ति। यथा गार्ग्यायणी अत्र षित्वात् ङीष् भवति, षिद्गौरादिभ्यः गार्ग्यायणी इति भवति। अत्र स्फ प्रत्ययः नहीं, अस्फ प्रत्ययः तत्र कृते सति प्राचां स्फ तद्धिता इति रूपेण अत्र सूत्रं वर्तते। गार्ग्यायणी तत्र ञ प्रत्ययान्तस्य एतत् रूपं भवति, क्षम्यताम्। अत्र तत्प्रत्ययः उच्यते स्त्रीप्रत्ययत्वेन, यस्य तत्र स्वरूपम् अस्ति प्राचां स्फ तद्धिता इति तत्सूत्रं वर्तते। यस्मात् अत्र स्फ प्रत्ययः भवति। स्फ प्रत्यये सति तत्र भिन्नरूपं निष्पद्यते। किं च तत्स्वरूपं वयं कथयामस्तावत्, क्षम्यताम्। तत्र क्षणं तत्र प्रतीक्षा करणीया भवति।
हाँ तत्र ययन्तात् अश्फा भवति स्त्रियां च तद्धितः। अत्र प्रयोगः तत्र गार्ग्यायणी इति प्रयोगः तत्र भवति। गार्ग्यायणी इति अत्र गार्ग्य शब्दात् अत्र गार्ग्यायणी इति भवति अश्फा प्रत्ययस्य। तात्पर्यं किमस्ति, अश्फा प्रत्ययान्तः यद्यपि तत्र स्त्रीत्वे अश्फा प्रत्ययः अपि भवति, अतएव अत्र एतस्य वृत्तिः लिखिता ययन्तात् अश्फा वा स्यात् स्त्रियाम्, अर्थात स्त्री द्योत्ये एव ययन्तात् तद्धितान्तात् प्रातिपदिकात् अत्र अश्फा प्रत्ययः भवति विकल्पेन, स च तद्धितः उच्यते, स च तद्धितः भवति। अर्थात अश्फा प्रत्ययान्तस्य तद्धितान्तमादाय प्रातिपदिक संज्ञां जातायां स्त्रीत्वे द्वेत्वे अत्र ङीषिषति अत्र भवति रूपं गार्ग्यायणी इति रूपम् अनेन उक्तं वर्तते। अत्र अष्टौ इति तात्पर्यम् अष्टौ एव प्रत्ययाः एवं भूताः यत्र स्वतंत्र प्रयोगः भवति समेषामपि, अतएव अत्र अष्टौ इति अत्र उक्तं वर्तते। अत्र अतएव अत्र स्वार्थिकाष्टावादयः एवं उक्तं वा सिद्धं तु स्त्रियाः प्रातिपदिकात् विशेषणत्वात् स्वार्थे इति प्रातिपदिका विशेषणं स्त्रीगणं स्वार्थिकाष्टावादयः नैवं विज्ञाते स्त्रियां विधेयायाम् इति नाम स्त्री समानाधिकारण प्रातिपदिकाति कथं तर्हि यत् प्रातिपदिकं स्त्रियां वर्तते तस्माट्टावादयः भवन्ति। तस्माट्टावादयः अत्र वर्तन्ते भवन्ति इत्यर्थः तेषां तत्र विधानं भवति। कस्मिन् अर्थे भवति? स्वार्थे। स्वार्थे तेषां अत्र वर्तते प्रयोगः। एवं अत्र उक्तं वर्तते। अग्रे तावत् उक्तमस्ति ननु चोक्तं तत्र समासान्तेषु दोषः इति। समासान्त विषये दोषः तदा उच्यते समासान्त विषयेपि दोषः नास्ति। कथं? तत्र समासान्ता अपि स्वार्थिकाः, तत्र स्वार्थिकाः सन्ति समासः, तत्र समास विषये तत्र स्वार्थिकाः वर्तन्ते इति एवं अत्र चिन्तितं। समासान्ता अपि स्वार्थिकाः उभयोः स्वार्थिकयोः परत्वात् समासान्ताः भविष्यन्ति, अतः अत्र कश्चन दोषः इति अत्र समाहितम्। अग्रे तावत् अत्र विचारः भवति यत् अयं कथं कालिका इति प्रयोगः, कालिका इति प्रयोगः कथं भवति उच्यते। अत्र प्रत्ययस्तात् कात् उदाप्य सुपाहित सूत्रेण अत्र क प्रत्ययः अत्र इत्त्वं जायते तेन कालिका इति भवति। अर्थात् वर्णे चानित्ये रक्ते इति वर्तमाने कालाच्च इति स्वार्थे कन् प्रत्ययात् तदपेक्षं च स्त्रीत्वत्वात् अत्र अतरङ्गं भवति, तेन परत्वात् कन् अत्र जायते टापि सति अत्र कालिका इति रूपं सिद्ध्यति। एवं कथं हरिणिका इति रूपं सिद्ध्यति? हरिण शब्दः अत्र प्रवृत्त्यन्तरम् अस्ति। हरिण इति शब्दः तस्मात् स्वार्थे हरित शब्दात् परत्वात् कन् अत्र प्रत्ययः भवति। अज्ञातादि कनस्तु बहिरंगत्वात् प्रागेव स्त्री प्रत्ययः सिद्ध्यति स्वार्थिकत्वात्, अतः अत्र हरिणिका इति भवति। अतएव उच्यते हरिण शब्द प्रकृत्यन्तरम् इत्यस्मिन् विषये हरित शब्द समानार्थक इति भावः। तत्र हरित शब्दस्य हरिका हरितिका इति भवति, हरिण शब्दस्य तु हरिणिका इति एव रूपं भवति। इत्थं भिन्नः तत्र हरिणी शब्दः यद्यपि तत्र हरिण जातेः अपि भवति एवं हरित इति शब्दात् अपि भवति। इत्थं तत्र विचारः सञ्जातः। अग्रे विचारः भवति कथं लोहिनिका इति। लोहिनिका इति रूपं कथं सिद्ध्यति? वक्ष्यति एतत् लोहितालिङ्गवाधनं वा इति विषये अग्रे तत्र विचारः भवति। अर्थात् तत्र न हि लोहिन शब्दः प्रातिपदिकम् अस्ति इति प्रश्नः इति विचारे अत्र प्रश्नः भवति। तस्मात् तत्र विचारः सञ्जायते अवश्य वक्तव्यताम्, अर्थात् एतस्य विषये अग्रे विचारः भवति। क्रियमाणेऽपि ज्ञापग्रहणे लोहितान् मणौ वर्णे चानित्ये
रक्ते च इति प्रतिपद विधानात् बलीयस्त्वात् स्त्री प्रत्ययं बाधित्वा कन एव यथा स्यात् एतदर्थम् अत्र वर्तते। तस्य विषये अग्रे विवेचनं भविष्यति। अद्य अत्र विरम्यते। सर्वेभ्यो नमः। जयतु संस्कृतं, जयतु भारतम्।